परिचयामि वारब्धु मनसा पदन्यास क्रीडा परिचयामि वारब्धु मनसा स्थलतस्ते खेलं भवना कलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरा गणितच्छलदाचक्षणं चरणाकमलं चारुचरिते चरणाकमलं चारुचरिते तैश्वर्यदायिनी महाभाग्यप्रदायिनी सदा भक्तक्षेमङ्करि देवी सदानन्दपूरे सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम् सर्वेश्वरि देवी प्रणमाम्यहम् पदन्यास क्रीडा परिचयामि वारब्धु मनसा पदन्यास क्रीडा परिचयामि वारब्धु मनसा स्थलतस्ते खेलं भवना कलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरा गणितच्छलदाचक्षणं चरणाकमलं चारुचरिते चरणाकमलं चारुचरिते तैश्वर्यदायिनी महाभाग्यप्रदायिनी सदा भक्तक्षेमङ्करि देवी सदानन्दपूरे सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम् सर्वेश्वरि देवी प्रणमाम्यहम् पदन्यास क्रीडा परिचयामि वारब्धु मनसा पदन्यास क्रीडा परिचयामि वारब्धु मनसा स्थलतस्ते खेलं भवना कलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरा गणितच्छलदाचक्षणं चरणाकमलं चारुचरिते चरणाकमलं चारुचरिते तैश्वर्यदायिनी महाभाग्यप्रदायिनी सदा भक्तक्षेमङ्करि देवी सदानन्दपूरे सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम् सर्वेश्वरि देवी प्रणमाम्यहम् पदन्यास क्रीडा परिचयामि वारब्धु मनसा पदन्यास क्रीडा परिचयामि वारब्धु मनसा स्थलतस्ते खेलं भवना कलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरा गणितच्छलदाचक्षणं चरणाकमलं चारुचरिते चरणा
सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम् सर्वेश्वरि देवी प्रणमाम्यहम् पदन्यासक्रीडा परिचयामिवारब्धु मनसा पदन्यासक्रीडा परिचयामिवारब्धु मनसा स्थलतस्ते खेलं भवनाकलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरा गणितच्छलदाचक्षणम् चरणाकमलं चारुचरिते चरणाकमलं चारुचरिते तैश्वर्यदायिनी महाभाग्यप्रदायिनी सदा भक्तक्षेमङ्करि देवी सदानन्दपूरे सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम् सर्वेश्वरि देवी प्रणमाम्यहम् पदन्यासक्रीडा परिचयामिवारब्धु मनसा पदन्यासक्रीडा परिचयामिवारब्धु मनसा स्थलतस्ते खेलं भवनाकलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरा गणितच्छलदाचक्षणम् चरणाकमलं चारुचरिते चरणाकमलं चारुचरिते तैश्वर्यदायिनी महाभाग्यप्रदायिनी सदा भक्तक्षेमङ्करि देवी सदानन्दपूरे सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम् सर्वेश्वरि देवी प्रणमाम्यहम् पदन्यासक्रीडा परिचयामिवारब्धु मनसा पदन्यासक्रीडा परिचयामिवारब्धु मनसा स्थलतस्ते खेलं भवनाकलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरा गणितच्छलदाचक्षणम् चरणाकमलं चारुचरिते चरणाकमलं चारुचरिते तैश्वर्यदायिनी महाभाग्यप्रदायिनी सदा भक्तक्षेमङ्करि देवी सदानन्दपूरे सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम् सर्वेश्वरि देवी प्रणमाम्यहम् पदन्यासक्रीडा परिचयामिवारब्धु मनसा पदन्यासक्रीडा
परिचयामि वारब्धु मनसा स्थलतस्ते खेलं भवना कलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरा गणितच्छलदाचक्षणम् चरणाकमलं चारुचरिते चरणाकमलं चारुचरिते ऐश्वर्यदायिनी महाभाग्यप्रदायिनी सदा भक्तक्षेमङ्करि देवी सदानन्दपूरे सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम् सर्वेश्वरि देवी प्रणमाम्यहम् पदन्यासक्रीडा परिचयामि वारब्धु मनसा पदन्यासक्रीडा परिचयामि वारब्धु मनसा स्थलतस्ते खेलं भवना कलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरा गणितच्छलदाचक्षणम् चरणाकमलं चारुचरिते चरणाकमलं चारुचरिते ऐश्वर्यदायिनी महाभाग्यप्रदायिनी सदा भक्तक्षेमङ्करि देवी सदानन्दपूरे सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम् सर्वेश्वरि देवी प्रणमाम्यहम् पदन्यासक्रीडा परिचयामि वारब्धु मनसा पदन्यासक्रीडा परिचयामि वारब्धु मनसा स्थलतस्ते खेलं भवना कलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरा गणितच्छलदाचक्षणम् चरणाकमलं चारुचरिते चरणाकमलं चारुचरिते ऐश्वर्यदायिनी महाभाग्यप्रदायिनी सदा भक्तक्षेमङ्करि देवी सदानन्दपूरे सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम् सर्वेश्वरि देवी प्रणमाम्यहम् पदन्यासक्रीडा परिचयामि वारब्धु मनसा पदन्यासक्रीडा परिचयामि वारब्धु मनसा स्थलतस्ते खेलं भवना कलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरा गणितच्छलदाचक्षणम् चरणाकमलं चारुचरिते चरणाकमलं चारुचरिते
देवी सदानन्दपूरे सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम् सर्वेश्वरि देवी प्रणमाम्यहम् पदन्यास क्रीडा परिचयामि वारब्धु मनसा पदन्यास क्रीडा परिचयामि वारब्धु मनसा स्थलतस्ते खेलं भवनाकलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरा गणितच्छलदाचक्षणम् चरणाकमलं चारुचरिते चरणाकमलं चारुचरिते तैश्वर्यदायिनी महाभाग्यप्रदायिनी सदा भक्तक्षेमङ्करि देवी सदानन्दपूरे सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम् सर्वेश्वरि देवी प्रणमाम्यहम् पदन्यास क्रीडा परिचयामि वारब्धु मनसा पदन्यास क्रीडा परिचयामि वारब्धु मनसा स्थलतस्ते खेलं भवनाकलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरा गणितच्छलदाचक्षणम् चरणाकमलं चारुचरिते चरणाकमलं चारुचरिते तैश्वर्यदायिनी महाभाग्यप्रदायिनी सदा भक्तक्षेमङ्करि देवी सदानन्दपूरे सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम् सर्वेश्वरि देवी प्रणमाम्यहम् पदन्यास क्रीडा परिचयामि वारब्धु मनसा पदन्यास क्रीडा परिचयामि वारब्धु मनसा स्थलतस्ते खेलं भवनाकलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरा गणितच्छलदाचक्षणम् चरणाकमलं चारुचरिते चरणाकमलं चारुचरिते तैश्वर्यदायिनी महाभाग्यप्रदायिनी सदा भक्तक्षेमङ्करि देवी सदानन्दपूरे सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम् सर्वेश्वरि देवी प्रणमाम्यहम् पदन्यास क्रीडा परिचयामि वारब्धु मनसा
पदन्यासक्रीडा परिचयामि वारब्धु मनसा स्थलतस्ते खेलं भवनाकलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरगणितच्छलदाचक्षणम् चरणाकमलं चारुचरिते चरणाकमलं चारुचरिते तैश्वर्यदायिनी महाभाग्यप्रदायिनी सदा भक्तक्षेमङ्करि देवी सदानन्दपूरे सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम् सर्वेश्वरि देवी प्रणमाम्यहम् पदन्यासक्रीडा परिचयामि वारब्धु मनसा पदन्यासक्रीडा परिचयामि वारब्धु मनसा स्थलतस्ते खेलं भवनाकलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरगणितच्छलदाचक्षणम् चरणाकमलं चारुचरिते चरणाकमलं चारुचरिते तैश्वर्यदायिनी महाभाग्यप्रदायिनी सदा भक्तक्षेमङ्करि देवी सदानन्दपूरे सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम् सर्वेश्वरि देवी प्रणमाम्यहम् पदन्यासक्रीडा परिचयामि वारब्धु मनसा पदन्यासक्रीडा परिचयामि वारब्धु मनसा स्थलतस्ते खेलं भवनाकलहं सा न जहति अतस्तेषान् शिक्षान् सुभगमणि मञ्जीरगणितच्छलदाचक्षणम् चरणाकमलं चारुचरिते चरणाकमलं चारुचरिते तैश्वर्यदायिनी महाभाग्यप्रदायिनी सदा भक्तक्षेमङ्करि देवी सदानन्दपूरे सकला भाग्यनायकी सर्वेश्वरि देवी प्रणमाम्यहम्